महाभारतम् कौरवाणां पराजयः। अर्जुनः किञ्चित् अग्रे गत्वा कौरवसेनायाः उपरि बाणवर्षणं कृत्वा उच्चैः शङ्खोद्घोषं कृतवान्। शब्दध्वनिं श्रुत्वा गावः मुखम् उन्नीय परिवृत्य धावनम् आरब्धवत्यः। अर्जुनस्य आगमनोद्देशः एतावता सफलीभूतप्रायः आसीत्। अतः अर्जुनः दुर्योधनम् आक्रान्तुं प्रयत्नं कृतवान्। तदा कौरववीराः सर्वे अवरोधं कृतवन्तः। अर्जुनः तेषां मध्ये स्थितं कर्णं दूरात् अभिज्ञातवान्। ततः उत्तरम् उद्दिश्य कर्णं लक्ष्यीकृत्य रथं चालयतु इति सूचितवान् सः। कर्णस्य पृष्ठतः स्थिताः सर्वे योद्धाः अर्जुनं सम्मुखीकृतवन्तः। अर्जुनः तान् पराजितवान्, कांश्चन मारितवान् अपि। घोरयुद्धम् अनुवृत्तम्। अर्जुनेन मारितेषु वीरेषु कर्णस्य अनुजः अपि अन्यतमः आसीत्। अनुजस्य मरणं दृष्ट्वा क्रोधाविष्टः कर्णः अर्जुनं सम्मुखीकृतवान्। अर्जुनः वस्तुतः एतत् एव इष्टवान् आसीत्। कर्णार्जुनयोः घोरं युद्धं प्रवृत्तम्। अन्ये सर्वे तयोः युद्धं निर्निमेषदृष्ट्या पश्यन्तः स्थितवन्तः। किञ्चित् कालानन्तरं व्रणितः कर्णः युद्धात् विमुखः जातः। कौरववीराः अर्जुनस्य युद्धनैपुण्यम् उत्तरस्य सारथ्यकौशलं च दृष्ट्वा नितरां सन्तुष्टाः जाताः। कर्णः यदा युद्धात् विमुखः जातः तदा अन्ये कौरववीराः युद्धम् अनुवर्तितवन्तः। अत्रान्तरे अर्जुनस्य दृष्टिः कृपाचार्ये पतिता। सः उत्तरं सूचितवान् यत् कृपाचार्यसमीपं रथं नयतु इति। अर्जुनस्य रथः कृपाचार्यरथं त्रिवारं प्रदक्षिणीकृत्य अग्रे आगत्य स्थितः। अर्जुनः शङ्खोद्घोषं कृतवान्। अनन्तरं प्रवृत्ते घोरे युद्धे कृपाचार्यः पराजयं प्राप्तवान्। कृपाचार्यस्य पराजयस्य अनन्तरं द्रोणः युद्धार्थम् आगतवान्। अर्जुनः द्रोणं नमस्कृत्य आचार्यवर्य, वनवासकारणतः वयं सर्वे श्रान्ताः स्म। तथापि युद्धे विमुखता तु न भवति अस्माकम्। यावत् भवान् माम् अभिलक्ष्य बाणप्रयोगं न करिष्यति तावत् अहं भवन्तम् उद्दिश्य बाणप्रयोगं न करिष्यामि इति उक्तवान्। ततः द्रोणः अर्जुनं लक्ष्यीकृत्य बाणप्रयोगं कृतवान्। वस्तुतः कौरवसेनायां द्रोणसमः महावीरः अन्यः कोऽपि न आसीत्। अर्जुनः तम् अपि बाणावरणेन आवृतं कृतवान्। एतद् दृष्टवत्यां कौरवसेनायां महान् हाहाकारः उत्पन्नः। एतद् दृष्ट्वा नितरां क्रुद्धः द्रोणसुतः अश्वत्थामा बाणप्रयोगेन अर्जुनं पीडितवान्। तदा अर्जुनः उत्तरं सूचितवान् यत् द्रोणसम्मुखात् रथम् अश्वत्थामसमीपं नयतु इति। उत्तरः तथैव कृतवान्। अर्जुनाश्वत्थाम्नोः युद्धं किञ्चित् कालं प्रवृत्तम्। अन्ते अर्जुनः एव विजयं प्राप्तवान्। एवं विजृम्भमाणः अर्जुनः पुनरपि द्रोणेन सह युद्धं कृतवान्। कर्णेन सह अपि पुनर्युद्धं प्रवृत्तम्। दुःशासनेन सह अपि युद्धं प्रवृत्तम्, किन्तु सर्वे पराजिताः। तदा भीष्मः युद्धार्थम् आगतवान्। अनन्तरं भीष्मार्जुनयोः घोरं युद्धं प्रवृत्तम्। उभौ अपि परस्परम् अस्त्रप्रयोगं कृतवन्तौ। अर्जुनः तु धाराकारेण बाणवृष्टिम् एव कृतवान्। अर्जुनस्य बाणप्रहारं सोढुम् अशक्नुवन् भीष्मः रथोपस्थः एव विसञ्ज्ञः जातः। तदा तदीयः सारथिः तस्य रथं सुदूरं नीतवान्। एतद् दृष्ट्वा दुर्योधनः एव स्वयं युद्धार्थम् आगतवान्। उभयोः अपि घोरातिघोरं युद्धं प्रवृत्तम्। युद्धसमये अर्जुनः एकेन प्रबलास्त्रेण दुर्योधनम् उरसि प्रहृतवान्।
एतस्मात् प्रहरात् त्रस्तः दुर्योधनः रथं परिवृत्य पलायितवान्। एवं पलायमानं दुर्योधनं दृष्ट्वा अर्जुनः उपहासवचनानि उक्तवान्। तानि श्रुत्वा नितरां कुपितः दुर्योधनः प्रत्यागत्य पुनरपि युद्धे प्रवृत्तः जातः। तम् अनुसृत्य अन्ये कौरववीराः अपि आगताः। अर्जुनः तैः सर्वैः सह युद्धं कुर्वन् एव मोहनास्त्रं प्रयुक्तवान्। एतस्य परिणामतः कौरवसेनायां स्थितानां सर्वेषां हस्ततः अस्त्राणि पतितानि, सर्वे मूर्छां गतवन्तः। तदा अर्जुनः उत्तरम् उक्तवान्, मित्र, शीघ्रं गत्वा भवान् वीराणाम् उष्णीषम् आनयतु। उत्तरया सूचितं खलु, पाञ्चालिकानाम् अलङ्कारार्थं वर्णमयानि वस्त्राणि आनेतव्यानि इति। कर्णस्य वस्त्रं पीतवर्णीयं, दुर्योधनस्य च हरितवर्णीयं, नीलवर्णीयम् अश्वत्थाम्नः। तानि आनयतु भवान्। भीष्मसमीपं तु मा गच्छतु भवान्, यतः मया प्रयुक्तं मोहनास्त्रं तं न बाधते इति। उत्तरः रथात् अवतीर्य गत्वा प्रमुखाणाम् उष्णीषम् आनीय रथे उपविष्टवान्। यदा तदीयः रथः मूर्च्छां गतायाः सेनायाः पार्श्वे गच्छति स्म, तदा कुरुवृद्धः भीष्मः अर्जुनं बाणप्रयोगेण अवरुद्धवान्। अर्जुनः तु भीष्मेण सह युद्धं कर्तुम् अनिच्छन् तदीयस्य रथस्य अश्वान् मारयित्वा अग्रे गतवान्। अत्रान्तरे दुर्योधनः सचेतनः जातः। निश्चिन्ततया गच्छन्तम् अर्जुनं दृष्ट्वा सः क्रोधेन सुखेन गच्छन्तं तं दृष्ट्वा अपि किमर्थं मौनम् आश्रीयते? सः यथा न गच्छेत् तथा अवरोधः क्रियताम् इति उच्चस्वरेण उक्तवान् दुर्योधनः। तच्छ्रुत्वा भीष्मः, दुर्योधन, विवेकः नष्टः न खलु भवतः? सर्वान् मूर्छितान् कृत्वा अर्जुनः न मारितवान् यत् केषाञ्चित् एव उष्णीषस्य प्राप्त्या तृप्तः अभवत् यत् तत्तु अस्माकं सौभाग्यम्। पराजयम् अङ्गीकरोतु भवान्। अर्जुनः गाः नयतु नाम इति उक्तवान्। भीष्मस्य उपदेशस्य अनुगुणं कौरवाः निर्णीतवन्तः यत् पराजयम् अङ्गीकृत्य प्रतिगन्तव्यम् इति। तेषां प्रतिगमनं दृष्ट्वा सन्तुष्टः अर्जुनः भीष्मं, द्रोणं, कृपम्, अश्वत्थामानम् अन्यान् कौरवप्रमुखान् च लक्षीकृत्य प्रणामबाणं प्रयुज्य अपरेण बाणप्रयोगेण दुर्योधनस्य किरीटं चूडारहितं कृतवान्। ततः सः उत्तरम् उद्दिश्य, शत्रवः पराजिताः, गावः रक्षिताः, अभीष्टं सिद्धं, सन्तोषेण गृहं गच्छावतावत् इति उक्तवान्। रथः शमीवृक्षसमीपं यदा आगतः तदा अर्जुनः रथं स्थगयतु इति उत्तरं सूचितवान्। ततः अस्त्राणि यथापूर्वं वृक्षे स्थापितानि। अर्जुनः सारथिस्थाने उपविशन्, पाण्डवाः सर्वे स्वस्य आस्थाने एव एतावत्पर्यन्तम् आसन् इति भवत्पिता यदि जानीयात् तर्हि नितरां चिन्ताक्रान्तः भवेत्। अतः भवान् तं वदतु यत् अहम् एव युद्धं कृत्वा कौरवान् जितवान् इति सूचितवान्। महानुभाव, भवता यादृशं युद्धं कृतं तादृशं युद्धं कर्तुं मादृशेन पामरेण कथं वा शक्येत? तथापि भवतः आज्ञा शिरोधार्या मम, अतः अहम् एव युद्धं कृतवान् इति पितरं वदिष्यामि इति उक्तवान् उत्तरः। वयं किञ्चित् विश्रान्तिसुखम् अनुभूय अश्वेभ्यः अपि आहारादिकं दत्त्वा अपराह्णे नगरं प्रविशाव। तदभ्यन्तरे भवान् गोपालकानां द्वारा पितरं प्रति जयवार्तां प्रेषयतु इति सूचितवान् अर्जुनः। अत्रान्तरे सुशर्माणं पराजित्य प्रत्यागतः विराटः सभाम् आयोजितवान् आसीत्। ज्येष्ठाः पुरप्रमुखाः वीराः च तस्य विजयस्य प्रशंसां कुर्वन्तः आसन्। कौरवसेना हठात्
आक्रमणेन गोसमूहं वशीकृत्य नीतवती इति तस्य विमोचनार्थम् उत्तरः बृहन्नलायाः सारथ्येन सह युद्धभूमिं गतवान् इति च अन्तःपुरस्त्रियः विराटं सूचितवत्यः। एतां वार्तां श्रुत्वा विराटः चिन्ताक्रान्तः सन् सुशर्मणा सह युद्धं कृत्वा प्रत्यागतान् सर्वान् वीरान् उद्दिश्य उत्तरस्य साहाय्यार्थं शीघ्रं गच्छन्तु। नपुंसकस्य सारथ्यम् अङ्गीकृत्य रणरङ्गं गतः मम पुत्रः न जाने सजीवम् अस्ति वा न वा इति उद्वेगेन उक्तवान्। विराटस्य भयं दृष्ट्वा धर्मराजः सान्त्वनस्वरेण बृहन्नलायाः सारथ्यम् अस्ति चेत् भवतः पुत्रः विजयी भविष्यति एव इत्यत्र नास्ति सन्देहः। न केवलं कौरवसेना अपि तु देवासुरसेना आगता चेदपि तस्य पराजयः न भविष्यति इति उक्तवान्। अत्रान्तरे एव विराटेन वार्ता प्राप्ता यत् उत्तरः शत्रून् जित्वा गवां विमोचनं साधयित्वा प्रत्यागच्छन् अस्ति इति। एतत् श्रुत्वा धर्मराजः उत्तरः विजयी भूय प्रत्यागच्छन् अस्ति इति तु महतः सन्तोषस्य विषयः। बृहन्नलायाः सारथ्यस्य कारणतः एव एषः विजयः सिद्धः इति उक्तवान्। पुत्रस्य विजयवार्तां श्रुत्वा नितरां सन्तुष्टः विराटः वार्ताहराय विशेषपुरस्कारं दत्त्वा आज्ञापितवान् यत् समग्रं नगरम् अलङ्कृत्य उत्तरस्य सवाद्यस्वागतार्थं विशेषसन्नाहः करणीयः इति। अनन्तरं सैरन्ध्रीम् उद्दिश्य अक्षफलम् आनयतु, तावत् कङ्केन सह क्रीडन् मनः विनोदयिष्यामि इति आदिष्टवान् सः। उभौ अपि द्यूतक्रीडार्थम् उपविष्टवन्तौ। क्रीडासमये विराटः धर्मराजम् उद्दिश्य पश्यतु कङ्कवर्य, वीराधिवीरान् अपि जित्वा मम पुत्रः विजयी जातः अस्ति इति साभिमानम् उक्तवान्। तदा धर्मराजः बृहन्नलायाः सारथ्ये सति जयः कथं वा न भवेत् इति पृष्टवान्। एतत् श्रुत्वा नितरां कुपितः विराटः ब्राह्मणाधम, मम पुत्रेण जये प्राप्ते अपि नपुंसकस्य तस्य सारथेः प्रशंसां करोति वा भवान्? किं वक्तव्यं किं न वक्तव्यम् इति एतावत् अपि न जानाति खलु भवान्? इदानीं भवान् क्षाम्यते मया, किन्तु पुनः एतादृशं वचनं यदि भवतः मुखात् निर्गच्छेत् तर्हि परिणामः घोरः स्यात्। जागरूकता भवतु भवतः इति उक्तवान्। तदा धर्मराजः भीष्मः, द्रोणः, अश्वत्थामा, कर्णः, कृपः इत्यादिभिः युक्ता कौरवसेना इन्द्रेण अपि जेतुं न शक्या। एवं स्थिते का कथा भवतः पुत्रस्य? कौरवसेनां जेतुं सामर्थ्यं तु बृहन्नलायाः अस्ति। अतः बृहन्नलायाः साहाय्यं प्राप्य भवतः पुत्रः कौरवसेनां जितवान् यत् तत्र न आश्चर्यं किमपि इति उक्तवान्। तत् श्रुत्वा विराटः कोपेन पुनः अपि तदेव वचनम् इति वदन् अक्षेण धर्मराजं मुखे प्रहृतवान्। धर्मराजस्य नासिकायां सः अक्षः पतितः। ततः रक्तधारा निर्गता। यावत् रक्तबिन्दवः भूमौ न पतिताः ततः पूर्वम् एव द्रौपदी धावन्ती आगत्य अञ्जलिना तत् रक्तं सङ्गृहीतवती। ततः धर्मराजस्य आन्तर्यं जानाति सा सुवर्णस्थालिकया रक्तं सङ्गृहीतवती। अत्रान्तरे द्वारपालकः अन्तः आगत्य उत्तरः बृहन्नलाच्च आगतवन्तौ इति उक्तवान्। तयोः दर्शनार्थम् अहं नितरां कुतूहली अस्मि, अतः तौ अचिरात् अन्तः प्रवेशयतु इति द्वारपालकम् उक्तवान् विराटः। तदा धर्मराजः द्वारपालकम् उद्दिश्य मन्दस्वरेण बृहन्नलाम् अन्तः मा प्रेषयतु, उत्तरः एकः एव अन्तः आगच्छतु। युद्धात् अन्यत्र यदि कोऽपि मां व्रणितं कुर्यात् तर्हि तं हरिष्यति बृहन्नला। एषा तस्याः प्रतिज्ञा अस्ति। यदि सा मम रक्तं पश्येत् तर्हि भवतः राजानं
सकुटुम्बं नाशयेत् इति उक्तवान्। ततः अन्तः आगतः उत्तरः पितरं साष्टाङ्गं नमस्कृत्य धर्मराजं चापि नमस्कृत्य तदीयनासिकातः रक्तस्रावं दृष्ट्वा खेदेन एतं महानुभावं कः एवं पीडितवान्, एतत् हीनकृत्यं कस्य वा अविवेकिनः इति पृष्टवान्। एषः अविवेकी नपुंसकं प्रशंसति स्म, न तु भवतः पराक्रमम्, अतः अहम् एव एवं प्रहृतवान् इति उक्तवान् विराटः। किम् इदम् अकार्यं कृतं भवता? ब्राह्मणशापः वडवाग्निः इव अस्माकं सर्वनाशं करिष्यति, अतः एतस्य स्नेहस्य सम्पादनं श्रेयस्करम् इति पितरं सूचितवान् उत्तरः। विराटः धर्मराजं क्षमां याचितवान्। तदा धर्मराजः, राजन्, मम कोपः तु तदा एव शान्तः। मम रक्तस्य भूमौ पतनं भवतः राज्यस्य एव हानिकरम् इति उक्तवान्। एतावता रक्तस्रावः स्थगितः आसीत्। तदनन्तरं बृहन्नला अन्तः आगता। सा विराटं धर्मराजं च विनयेन नमस्कृत्य स्थितवती। तदा बृहन्नला अपि यथा शृणुयात् तथा विराटः उत्तरम् उद्दिश्य उच्चस्वरेण, वत्स, कुलोचितः व्यवहारः कृतः अद्य भवता। भवादृशः शूरः अन्यः नास्ति एव लोके। महापराक्रमी कर्णः कथं भवता जितः? महायोद्धा भीष्मः कथं वा पराजितः? द्रोणः, तत्पुत्रः अश्वत्थामा च महाशूरौ। कृपाचार्यं दृष्ट्वा तु वीराधिवीराः अपि शरणं गच्छन्ति। एतान् सर्वान् जित्वा भवान् गवां विमोचनं साधितवान्, यत् तत्तु नितरां श्लाघ्यम् इति उक्तवान्। तत् श्रुत्वा उत्तरः, गवां विमोचनं मया न साधितं, शत्रूणां जयः अपि मया न सम्पादितः। कश्चन दैवांशसम्भूतः महापुरुषः तत्सर्वं कृतवान्। शत्रून् दृष्ट्वा पलायमानं मां दृष्ट्वा सः रथम् आरुह्य माम् एव सारथिं कृत्वा युद्धं कुर्वन् जयं सम्पादितवान् इति उक्तवान्। अनुवर्तते।